ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమ శ్రీ ఉమామహేశ్వర స్తోత్రం ఇది శంకరాచార్య విరచితం ఈ స్తోత్రం సర్వ సౌభాగ్యాన్ని ఇచ్చి శతాయుష్ ఇస్తుంది అని చెప్తారు సోమవారాల్లో మరియు ప్రతిరోజు ప్రదోష సమయంలో పఠిస్తే లేదా విన్న భక్తితో చేయాలి మంచి ఆరోగ్యాన్ని ఇచ్చే ఐశ్వర్యాన్ని కూడా ప్రసాదించే స్తోత్రంగా చెప్పబడింది మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టండి వాటిని విని భగవంతుని కృపకు వార్తలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ పరస్పరా శ్లిష్టవ పరస్పర न केन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणे नार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्याम् नमसिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्णिन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमसिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः नमशिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्याम् नमस्तिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तवृदं बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमस्ति वाभ्यां कलिनाशनाभ्यां कङ्काळकल्याणवपुर्धराभ्याम् कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमसिवाभ्यां पशुभापहाभ्यम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां समो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमसिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः नमः नमस्तिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदा मल्लिकदामवृद्या शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणभद्रहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति इति श्री उमामहेश्वरस्तोत्रं सम्पूर्णं यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा शङ्करा नमोऽस्तु ते सर्वं श्रीशिवार्पणमस्ति